शमानय स्वाहा ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्यै नमः ॐ नमः शिवाय ॐ श्रीगुरुदत्तात्रेयाय नमः

करुणार्नवं विपदाहरं चिन्मयं प्रणमां यघं दत्तात्रेयं प्रियदैवतं सर्वात्मकं विश्वम्भरं करुणार्णवं विपदाहरं चिन्मयं प्रणमां यघं बालरूपं हास्यवदनौ शङ्कचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमां षड्भुजं स्तवनप्रियं त्रिगुणात्मकं भवतारकं शिवकारकं सुरवन्दितं चिन्मयं प्रणमां यगं प्रणवगायनतोषितम् पूजितं प्रणवात्मकं परमेश्वरं चिन्मयं प्रणमाम्यहम् कोटिभास्करसदृशं तेजस्विनं तेजोमयं सद्गुरुं गुरूणां गुरुं चिन्मयं प्रणमाम्यघम् विश्वनाटकाचालकं ज्ञानगम्यं निर्गुणं भक्तकारणसम्भूतं चिन्मयं प्रणमाम्यहं बालयोगे ध्यानमग्नं त्रिविधतापानिवारकं दीननाथं सिद्धिदं चिन्मयं प्रणमाम्यहम् जनक जननी बंधुसुदा सरसरासर्वास्थ मम ये मतृगामी हिन्मय प्रकटी भवाचित दत्तात्रेय हिन्मयास्तक संपूर्ण ओम द्रा दत्तात्रेयाय नमः दत्तात्रेयाय नमः ओम द्राम दत्तात्रेयाय नमः श्री नाम भजनम वेद पादनुत तोषित दत्ता श्रावित शास्त्र विरोधक दत्ता वेदपातनु श्रावितशास्त्रविरोधकदत्त दत्त श्रावितशास्त्रविरोदकदत्त संमतवेदशिरोमतदत्त सम्पृष्टेश्वरासत्रियदत्ता कर्मे कर्मेत कर्मे तत्त्वा ता, कर्मे मुचितः सन्निधिकारकदत्त सह्यमहीधरवासिं दत्त सह्य दत्त कमला पत्तन भिक्षुक दत्त चाण्डिल्यानुग्राहक दत्त योगासाङ्गज्ञेश्वर दत्त योगफलाभिज्ञेश्वर दत्त शिक्षितपादञ्जलप्रददत्त दत्त असङ्ग अक्रिय अविकृतदत्त स्वाश्रय श्योदकदत्ता स्विकाशा विश्व दत्ता जीवे चिराजी दत्ता वृष्टि सामच्य समस्यागत गुण कोय दर दत्ता, दत्ता। नानाकर्मा गति प्रदत्ता स्वभक्त मैनाश कदत्ता नन सूयात्रियालादकदत्ता मचाज्यवतारात्मकता प्रहलादाग्राहक दत्ता असुरासुरक्षक दत्ता ज्ञानकांड संदर्शक दत्ता नव विधक्तिपरायण दत्ता स्वंत्र जापकता योग दत्ता सती महात्म्य दत्ता सच्चन सूयात कृतवीरियाकदत्ता जम्बाख्यासुरक घातक दत्ता देवेन्द्रीषापक दत्ता अर्जुन हृदय वर प्रदत्ता मोक्षेर्जुन संस्तुतत्ता शिल्पज्ञोतिशंसकदत्ता कामशास्त्र विज्ञापक दत्ता सप्तग्रह विद्रावक दत्ता दत् वरदायक का दत्ता कर्म दत्ता जटिंग पीड़ाकत्ता भीत प्राज्ञालादक दत्ता श्रवणादिविद्योतक दत्ता सयोग विज्ञापकता विमुक्तचरिया जल्पकदत्ता शक्तभक्तोजक दत्ता भागवरा मलादक दत्ता अर्जुन सायुज प्रदत्ता रेणुका भी श्रद ता ऋतजुग्राहक दत्ता मदा लाग्राहक दता अलर्क राज्योत्कर्षक दत्ता अलर्क राज्यज कोग सिद्धिंदर्शक दत्ता योग दत्ता मृत्यु लक्ष्मण सपक दत्ता अलर्क गीतोत्तम गुण दत्तालर्क दत्ता, नृपाश्रय दत्ता आयुरा जरद प्रदत्ता नघुषा शेषारिस्ता द्रावक दत्त इंदुमती हृदर्शक दत्ता प्रकटित नघुष सुतेजो दत्ता गादि हुण्डासुरबलदत्ता आयुर्विप्सा पूरक दत्ता यदुराजानुग्राहकदत्ता बहुगुरुसत्त्व दत्त्वग्राहकदत्ता श्रीयदुवं जाग्लादक दत्ता मन्वन्तरसत्कीर्तिगदत्ता सप्तदिविपक्ष्मा प्रिय दत्ता हिमक वंशोदारक दत्ता पूरी तनोरदत्ता उपासना कांड प्रिय दत्ता देहा देखा द्रव्योदोधक दत्ता शरीर दोषा दर्शक दत्ता तनुषाफ्य दोतक दत्ता ऋचिकतप आख्यापक दत्ता भाषित सुंदर सुंदर भाषित सुंदरसुरा सुंदर भाषित सुंदुरमृत दत्ता सुषितमृतत्ता जल्दित वैश्योत्तम गत्ता अभिवीक्ष्युता दुर्गत दत्ता नाधर्मद्योतकता निषेधविधिंदर्शक दत्ता वैष्णवधर्मा दर्शक दत्ता सन्माघात्म्योतकदत्ता मघस्नान ख्यापकत्ता भाषित राष्ट्रोचन दत्ता जन रोचक दत्ता सोमकीर्तिपताकता अधर्म साध्वस दत्ता अधर्म साध्वसा सास हक दत्ता वर्णाश्रमुषकारक दत्ता ब्रह्मचारी वृषोदक दत्ता मृहस्थधर्मद्योतक दत्ता श्राद्धसुब्धति दर्शक दत्ता दर्शित सीधी निर्णय दत्ता कृतदुष्करविनिर्णय दत्ता प्रायश्चित्ततापकदत्ता कर्णविपाकज्ञापकदत्ता सत्संसार द्योतकदत्ता वनस्ततप वनस्ततप आदर्शकदत्ता पञ्चप्रलया सङ्गतदत्त सम्मतसंन्याशाश्रमदत्त संमतसंन्यासाश्रमदत्ता स्वभक्तचित्ताह्लादकदत्ता सुकर्मयोगस्थापकदत्ता इति दत्तपुराणे त्रिदत्तभजनं सम्पूर्णम् ॐ द्रां दत्तात्रेयाय नमः ॐ द्रां दत्तात्रेयाय नमः ॐ द्रां दत्तात्रेयाय नमः ॐ द्रां दत्तात्रेयाय नमः श्री दत्ताष्टकं वकट् गुरुमूर्तिं चिदाकाशं सच्चिदानन्दविग्रहं निर्विकल्पं निराबादं दत्तमानन्दमाश्रये गुरुमूर्तिं चिदाकाशं सच्चिदानन्दविग्रहं निर्विकल्पं निराबाधं दत्तमानन्दमाश्रये योगातीतं गुणातीतं सर्वरक्षाकरं विभुं सर्वदुःखहरं देवं दत्तमानन्दमाश्रये अवधूतं सदा ध्यानं वौधुम्बरसुधोभितम् अनघाप्रियविभुं देवं दत्तमानन्दमाश्रये निराकारं निराभासं ब्रह्मविष्णुशिवात्मकं निर्गुणं निष्कलं शान्तं दत्तमानन्दमाश्रये अनसूयासुतं देवं अत्रिवंशकुलोद्भवं दिगम्बरं महातेजं दत्तमानन्दमाश्रये सह्याद्रिवासिनं दत्तं आत्मज्ञानप्रदायकम् अखण्डमण्डलाकारं दत्तमानन्दमात्रये पञ्चयज्ञप्रियं देवं पञ्चरूपसुशोभितं गुरुपरं परं वन्दे दत्तमानन्दमाश्रये दत्तमानान्दं दत्तमानन्दाश्रकं यः पठे सर्वविद्याजयं लभे दत्तानुग्रहफलं प्राप्तं दत्तमानन्दमाश्रये

आदौ ब्रह्ममुनीश्वरं हरिहरं सत्वं व्रजस्तामसं ब्रह्माण्डं च त्रिलोकपावनकरं त्रैमूर्तिरक्षाकरं भक्तानाभयार्दरूपै सहितं सोऽहं स्वयं भावयन् सोऽहं दत्तदिगम्बरं दिगम्बरं वसतु मे चित्ते महत्सुन्दरम् विश्व विष्णुम स्वयं शिवम ब्रह्मा मुनींद्रम ब्रह्मेन्द्रादिशुरोगणाचितम सच सुद्रम सत्त लोकम स्वयं जनमध्याम सोहम दत्तंबरम वसत मे चिते महत्सुंदर आदित्यादिग्रहास्वधासुषिगणं वेदोक्तमार्गे स्वयं वेदं शास्त्रपुराणपुण्यकथितं ज्योतिस्वरूपं शिवम् एवं शास्त्रस्वरूपयात्रान् त्रयगुणैस्तैलोक्यरक्षाकरं सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महस्सुन्दरम् उत्पत्तिस्थितिनाशकारणकरं कैवल्यमोक्षाकरं कैलासादिनिवासिनं शशिधरं रुद्राक्षमालागलं हस्ते चापदनुशरांश्च मुसलं खष्पाङ्गचर्मां चर्माधरं सोऽहं दत्तदिगम्बरं वसतु मे चिते महत्सुन्दरम् शुद्धं चित्तमयं सुवर्णमयदं बुद्धिं प्रकाशामयं भोग्यं भोगमयं निराहतमयं मुक्तिप्रसन्नामयं दत्तं दत्तमयं दिगम्बरमयं ब्रह्माण्डसाक्षात्करं सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् सोहांरूपमयं परात्परमयं निस्सङ्गनिर्लिप्तकं नित्यां शोद्धनिरञ्जनं निजगुरुं नित्योत्सवं मङ्गलं सत्यं ज्ञानमनन्तब्रह्महृदयं व्याप्तं परोदैवतं सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरं काषाय करदण्डधारपुरुषम् रुद्रार्षमालागलं भस्मो दोलितलोचनं कमलजं कोल्हापुरीभिक्षणं काशी स्नानजपादिकं यदि गुरो तन्माहुरीवासितं दत्तदिगम्बरं वसतु मे चिते महत्सुन्दरं कृष्णातीरनिवासिनं निजपदं भक्तार्थसिद्धिप्रदं मुक्तिं दत्त दिगंबर यति गुरु नास्ती लोकांजन सत्यम सत्यम सत्य लोक महिमा प्राप्त भागो भाग्योदय सोहम दत्त दिगंबर वसतु मे चिते महसुंदर श्रीमच्छंकराचार्य विरचित श्री दत्तास्तक संपूर्ण लोका समस्ता भवन्तु लोका समस्ता सुखिनो लोका समस्ता सुखिनो स्वस्ति ओम द्राम दत्तात्रेयाय नमः ओम द्राम दत्तात्रेयाय नमः ओम द्राम दत्तात्रेयाय नमः ओम द्राम दत्तात्रेयाय नमः ओम द्राम दत्तात्रेयाय दत्ता दत्ता नमः ॐ द्रां दत्तात्रेयाय नमः